श्रीमते रामानुजाय नमः। घुष्यति यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम्। घुष्यति यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम्। श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासे त्यालापनं प्रतिपदं कुरु मे मुकुन्द। जयतु जयतु देवो देवकीनन्दनोऽयं जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः। जयतु जयतु मेघश्यामलः कोमलाङ्गो जयतु जयतु पृथिवी भारनासो मुकुन्दः। मुकुन्दमूर्धना प्रणिपात्य याचे भवन्तमेकान्तमियन्तमर्थम्। अविस्मृतिः तोच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात्। नाहं वन्दे तव चरणयो द्वन्द्वमाद्वन्द्वहेतुः। कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुं। रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुं। भावे भावे हृदयभवने भावयेयं भवान्तं। नास्थाधर्मे नवसुनिचये नैव कामोपभोगे। यद् यद् भव्यं भवतु भगवान् पूर्वकर्मानुरूपम्। एतत् प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि। त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु। दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकप्रकामम्। अवधीरितशारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि। कृष्ण त्वदीयपदपङ्कजपञ्जरान्तः अद्यैव मे विशतु मानसराजहंसः। प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते। चिन्तयामि हरिमेव सन्ततं मन्दमन्दसिताननाम्बुजं नन्दगोपतनयं परात्परं। नारदादिमुनिवृन्दवन्दितं करचरणसरोजे कान्तिमन्नेत्रमीने। श्रममुषिभुजवीची व्याकुले गाधमार्गे हरिसरसि विघाय्य पीयते जुजलौघं।
भवमरुपरिखिन्नः खेदमाद्य त्यजामि सरसिजनयने सशङ्खचक्रे मुरभिधिमाविरमासचित्तरन्तुं सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम् माभिर्मन्दमनो विचिन्त्य बहुधा यामि स्थिरं यातनः नामीनः प्रभवन्ति पापरिपवास् स्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्राणभारार्दितानां विषमविषयतो ये माज्जतामाप्लवानां भवतु शरणमेको विष्णुपोतो नराणां भवजलधिमगाधं दुस्तरं निस्तरेयं कथमहमिति चेतो मास्मगाकातरत्वं सरसिजदृशि देवे तावकी भक्तिरेका नरकभिधिनिषण्णा तारयिष्यत्यवश्यं तृष्णातो ये मदनपवनोद्धूतमोहोर्मिमाले दाराभरते तनयसहजा ग्राहसङ्घाकुले च संसाराख्ये महति जलधो मज्जतां न स्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मास्रो संस्राभ्य बन्धं तव चरितमपा शान्यदाख्यन्न जातं मा स्मरसं माधव त्वामपि भुवनपते चेतसा पन्नुवानान् मा भुवं तोत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरं पाणिद्वन्द्वसमरचयाच्युतकथा श्रोतद्वयं त्वं शृणु कृष्णं लोकय लोचनाद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्राघ्राणमुकुन्दपादतुलसीं मुरधन्नमाधोक्षजम् हे लोका शृणुता प्रसूतिमरणव्याधिश्चिकित्सामिमां योगज्ञसमुदाहरन्ति मुनये यं यज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतं कृष्णाख्यमापीयतां तत्पेतं परमौषधं वितनुते निर्वाणमात्यान्तिकम् हे मर्त्यः परमं हितं शृणुत वो वक्ष्यामि संक्षेपतः संसाराणवमापदूर्मि बहुलं सम्यक् प्रविश्य स्थितः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुं
मन्त्रं श प्रणवं प्रणामसहितं प्रावर्तयद्यं मुहो पृथिवीरेणुरणोपयांसि कणिकास्फल्गुस्फुलिङ्गो लघुः तेजो निःश्वसनं मरोत्तनुतरं रन्ध्रं शुचुष्मं नभः क्षुद्रारुद्रपितामहा प्रभृतया कीटाः समस्तासुरा दृष्टे यत्र सतावको विजयते भूमावधूता बधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोद्गीर्णबाष्पाम्बुना नित्यं तोच्चरणारविन्दयुगलाध्यानामृतास्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम् हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्रकरुणापारीण हे माधव हे रामानुज हे जगत्रयगुरो हे पुण्डरीकाक्ष माम् हे गोपीजननाथ पालय परं जानामि न त्वां विना भक्तापाय भुजङ्गगारुणमणिः त्रैलोक्यरक्षामणिः गोपीलोचनचातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुचा द्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः शत्रुक्षेदैकमन्त्रं सकलमुपनिषद् वाक्यसम्पूज्यमन्त्रं संसारोत्तारमन्त्रं समुपचिततमास् सङ्गनिर्याणमन्त्रं सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसान् द्रष्टसन्त्राणमन्त्रं जूहे श्रीकृष्णमन्त्रं जप जप सततां जन्मसाफल्यमन्त्रं व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधं दैत्येन्द्रार्तिकरौषधं त्रिभुवनी सञ्जीवनैकौषधम् भक्त्यात्यन्तहितौषधं भवभयप्रदं शनैकौषधं श्रेयः प्राप्तिकरौषधं पिब मनः श्रीकृष्णदिव्यौषधम् आम्नायाभ्यसनान्यरान्यरुद्रितं वेदव्रतान्वान्वयम् मेदच्छेदफलानि पूर्तविदयाः सर्वे हुतं भस्मनि तीर्थानामवगाहनानि च गजस्नानं विना यत्पदा द्वन्द्वाम्भोरुह संस्मृतिर्विजयते देवस्य नारायणः श्रीमन्नामप्रोच्य नारायणाख्यं केन प्रापुर्वाञ्छितं पापिनोऽपि आनः पूर्वं वाक्प्रवृत्तान् तस्मिन् तेन प्राप्तं गर्ववासादिदुःखम् मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीयमदनुग्रह एष एव त्वद्भृत्य भृत्य परिचारक भृत्य भृत्य भृतस्य भृत्य इति मां स्मर लोकनाथ नाथेनः पुरुषोत्तमे त्रिजगता मेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कं चेत् पुरुषाधमं कतिपया
ग्रामे समल्पार्थदं सेवायै मृगयामहे नरमहो मोगावरागा वयं मदनपरिहरस्थितिं मदीये मनसि मुकुन्दपदारविन्दधाम्ने हरनयन कृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमं मुरारेः तत्त्वं ब्रुवाणानि परस्मात् मधुक्षरन्ति वसतां फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायणगोचराणि इदं शरीरं परिणामपेशलं पतत्यवश्यं श्लथसन्धिजर्झरं किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिब दाराबारा करवरसुता ते तनुजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गप्रसादः मुक्तिर्माया जगदविकलं तावकी देवकी ते माता मित्रं वलरिपुसुतास्त्वय्यतृण्यन्न जाने कृष्णो रक्षतु नो जगत्रय गुरु कृष्णं नमस्यंस्म्यहं कृष्णे नामरसत्रवो विनिहता कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहं कृष्णे तिष्ठति विश्वमेतदखिलं हे कृष्ण संरक्ष माम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णोः कृपां परमकारुणिकः किल त्वं संसारसागरनिमग्नमनन्तदीनम् उद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायणपादपङ्कजं करोमि नारायणपूजनं सदा वदामि नारायणनामनिर्मलं स्मरामि नारायणतत्त्वमव्ययं श्रीनाथ नारायण वासुदेव श्रीकृष्णभक्ता प्रियचक्रपाणे श्रीपद्मनाभाच्युत कैटभारे श्रीरामपदमाक्ष हरे मुरारे अनन्तवैकुण्ठमुकुन्द कृष्ण गोविन्द दामोदर माधवेति वक्तुं समर्थोऽपि न वक्ति कश्चित् अहो जनानां व्यसनाविमुख्यं ध्यायन्ति ये विष्णुमनन्तमव्ययम् हित्पद्ममध्ये सततं व्यवस्थितं समाहितानां सतताभयप्रदं ते यान्ति सिद्धिं परमां च वैष्णवीं क्षीरसागरतरङ्गशीकरा सारतारकितचारुमूर्तये भोगी भोगशयनीय सायिने माधवाय मधुविद्युषे नमः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मसरावभूतां तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मसरावभूतां तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण